श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। वनस्पतिरसोद्भूतो गन्धाढ्यो गन्धोत्तमः आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपमग्राहयामि दीपं दर्शयामि साज्जन्यवर्धयुक्तं वह्निराजोजितं मया दीपं गृहाण देवेश त्रैलोक्यतिमिरामः। दीपं दर्शयामि धूपदीपान्तरेण महानैवेद्यं निवेदयामि। ॐ प्राणदा अपानदाभ्यानदा प्रचोदापरिवोदा अन्यांस्ते समन्तभर्नुहेतया पावको अस्मभ्यग्नो शिवो भव। चतुरस्रमण्डलप्रथमा तदुपरिनैवेद्यमात्रनिधायेनो गायत्रीमन्त्रेणो पात्रान् सम्प्रोक्षयेनो सत्यं परतेन परिभिञ्जामि नैवेद्यं निवेदयामि। ॐ प्राणाय समाः ॐ अपानाय समाः ॐ व्यानाय समाः ॐ उदानाय समाः ॐ समानाय समाः ॐ ब्रह्मणे नमः। मध्ये पानीयं समर्पयामि पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय समाः ॐ अपानाय समाः ॐ व्यानाय समाः ॐ उदानाय समाः ॐ समानाय समाः ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। प्रार्थनापूर्वक नमस्कारं करो।